पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयाय शंयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावदुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यवितस्तनूनाम् पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सहस्रात् स नः पर्षदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेढ्यो अध्वरेषु सनाच्च होता नव्यश्च सस्ये स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णुरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवे लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। संवेद पुष्पवान् प्रजावान् पशुमान् भवति य एकवा अपां पुष्पम्